శ్రీమన్నారాయణీయము 50వ దశకము వత్సాసుర బకాసుర సంహారం. तरल मधुकृद्बृन्दे बृन्दावनथ मनोहरे पशुपशिशुभिसाकं वत्सानुपालनलोलुपः हलधर सखो देवा श्रीमन्विचेरितधारयन् गवलमुरळीवेत्रं नेत्राभिरामतनुद्युतिः विहित जगति रक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं बृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितन्तरुवल्लरी सलिलधरणी गोत्र क्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरळीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षथाः रभसविलसत्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्धं रन्ध्रप्रतीक्षमुदीक्षितं तमथ चरणे बिभ्रत् विभ्रामयन्मुहुरुच्चकैः कुहचन महावृक्षे चिक्षेपिथ क्षतजीवितम् निपतति महादैत्ये जात्यादुरात्मनि तत्क्षणं निपतनजवक्षुण्णा क्षोणीरुह क्षतकानने दिवि बृन्दारकः कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धान्योर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सहेलमुदैरयः झटिति दनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पाथः पातुं गता भवदादयः चलितगरुतं प्रेक्षाम् आर्भकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः स किल निगिलन्नग्निप्रख्यं पुनर्धृतमुद्वमन् दलयितुमगात्रोट्याः कोट्या तदाशु भवान् विभो खलजनभिदा चुञ्चुः चञ्चू प्रगृह्य ददारतम् सपदि सहजां सन्दष्टुं वा मृतां खलु पूतनाम् अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् बके सुमनोगणे किरति सुमनो बृन्दं बृन्दावनात् गृहमय्यथाः ललितमुरळीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्यारादा आरूढमोदमुदीक्षितः जनितजननी नन्दा नन्दः समीरणमन्दिरा प्रथितवसते शौरे दूरीकुरुष्व ममामयान् కృష్ణ. వత్సాసుర బకాసుర సంహారము అను 50వ దశకము సమాప్తం. ఓం నమో భగవతే వాసుదేవాయ.
ॐ श्रीहरये नमः। रमारमण गोविन्द गोविन्द। श्रीकृष्णार्पणमस्तु।